ॐ देवताकादशुद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। आत्रमालाधरं शङ्खं चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। कोरग्रहे पीडितानां भक्तानां भयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। ॐ देवताकादशुद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। आत्रमालाधरं शङ्खं चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। कोरग्रहे पीडितानां भक्तानां भयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। ॐ देवताकादशुद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। आत्रमालाधरं शङ्खं चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। कोरग्रहे पीडितानां भक्तानां भयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। ॐ देवताकादशुद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनरसिंहमहावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये।
आत्रमालाधरं शङ्खं चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये कोरग्रहे पीडितानां भक्तानां भयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा।